Why should you subscribe to this video channel? Because once you subscribe to my channel, any new videos that I publish will show up in your subscriptions feed. How do I subscribe to this channel? It's easy. Just press the red button right at the bottom of this video. Does it cost money to subscribe? No, it's absolutely free and will always remain free. It's always nice to share the good things in life. So do share this channel link with all your friends and relatives. Happy chanting! Srimad Bhagavate Dashamaskande Atha Navatitamodhyayaga Shri Shuka Uvacha Sukham Swapuryam Nivasan Dwarakayam Shriyapatihi Sarva Sampat Samriddhayam Jushtayam Rishni Pungavaihi Sribischottama Veshabihi Navayauvana Kantibihi Kandukadibhir Harmyeshu Kridanti Bhistadidhyubihi Nityam Samkulamargayam Madachudbhir Matangajaihi Swalankritair Bhatairashvaihi Rathaischa Kanakojwalaihi Udyano Bhavanadhyayam Pushpitadrumarajishu Nirvishad Bhringa Vihagaihi Naditayam Samantataka Reme Shodasha Sahasra Patni Nameka Vallabhaga Tavad Vichitra Ruposau Tadgriheshu Mahardhishu Prodhullotpala Kalhara Kumudam bojarenu bihi vasitamalato yeshu kujad bijakuleshu cha bijahara vigahyambo hridinishu mahodayah kujakunkumaliptangah parirabdhascha yoshitam upagiyamano gandharvaihi Mridanga Panavanakan Vadayadbhir Mudavinam Sutamagada Vandibihi Sijyamano Chutastabihi Hasanti Bhismare Chakaihi Pratishinjan Vichikride Yachibhir Yacharadiva Taklinna Vastra Vivrito Rukuja Pradeshaha Sinchantya udhrita brihat kabara prasunaha Kantam smare chakajihi rashayopaguhya Jata smarotsavala sadvadana virejuhu Krishnastu tatstana vishajjita kumkumasra Krida vishangaduta kuntala vrindabandah Sinchan muhuryuvadibhi pratishityamano Reme karenu virivebha patiparitak Natanam nartakinam cha Gita vadyopajivinam Krida lankaravasamsi Krishno dattasya jastriyak Krishna seivam viharato Gatyala pechitasmitaihi Narmachveli parishwangaihi Strinam kilahritadhiyaka Uchur mukundai kadiyogira unmatta vajjadam Chintayantyora vindacham Tani megadadashrunu Mahishya uchuhu Kuraribilapasitvam vita nidrana sheshe Swapiti jagati ratramishwaro gupta bodhak Vayamiva saki kachit gada nirbhinna chetaha Nalina nayanaha sodara lilekshitena Netre nimilayasi naktama drishta banduhu Tvamro ravishikarunam bata chakravaki Dasyam gada vayamiva chuta pada jushtam Kimvasrajam sprihayase kavarena vodum Bhobo sadanishtanase udanvan Alabdhanidrodigata prajagarak Kimvamukundapakritatmalanchanak Praptamdasham tvam jagatodurathyayam Tvam yakshmana balavatasi grihita indo Chinastamo nanijadiditi bhikshinoshi
kachin mukunda gaditani yathavayam tvam visvritya bhostagita giru balakshya senah kintva charitam asmabhihi malayanilate priyam govinda panga nirbhinne hridirayasi nasmaram meghashrimam tvamasi daito yadavendrasya noonam श्रीवत्सांगं वयमिव भवान् ध्यायति प्रेमबद्धः अत्युत्कण्ठशबलहृदयोऽस्मद्विदो बाष्पधाराः स्मृत्वा विसृजसि मुहुर्दुःखदस्तत्प्रसङ्गः प्रियरावपदानि भाषसे मृतः सञ्जीविकया नया गिरा करवाणि किमद्य ते प्रियं वद मे वल्गितकण्ठकोकिल न चलसि न पदस्युदारबुद्धे क्षितिधर चिन्तयसे महान्तमर्थम् अपि बत वसुदेवनन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विधर्तुं शुष्यद्रदाकर्षिता बत सिन्धुपत्न्यः सम्प्रत्यपास्तकमलश्रिय इष्टभर्तुः यद्वद्वयं मधुपते प्रणयावलोकम् अप्राप्यमुष्टहृदया पुरुकर्षिता स्म हंसस्वागतमास्यतां पिबपयो ब्रूह्यङ्गशौरे कथां दूतं त्वां नु विदाम कच्चिदजितस्वस्त्यास्त उक्तं पुरा किं वा नश्चलसौहृदस्मरति तं कस्माद्भजामो वयं क्षौद्रालापयकामदं श्रियमृते सैवैकनिष्ठा स्त्रियाम् इति दृशेन भावेन कृष्णे योगेश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गतिं श्रुतमात्रोऽपि यस्त्रीणां प्रसह्याकर्षते मनः उरुगायोरुगीतो वा पश्यन्तीनां कुतः पुनः या सम्पर्यचरन् प्रेम्णा पादसंवाहनादिभिः जगद्गुरुं भर्तृबुद्ध्या तासां किं वर्ण्यते तपग एवं वेदोदितं धर्मम् अनुतिष्ठन् सतां गतिः गृहं धर्मार्थकामानां मुहुश्चादर्शयत्पदम् आस्थितस्य परं धर्मं कृष्णस्य गृहमेधिनाम् आसन् षोडशसाहस्रं महिष्यश्च शताधिकं तासां स्त्रीरत्नभूतानाम् अष्टौ या प्रागुदाहृताः रुक्मिणी प्रमुखा राजन् तत्पुत्राश्चानुपूर्वशः एकैकस्यां दश दश कृष्णोजी जनदात्मजान् यावत्य आत्मनो भार्याः अमोघगतिरीश्वरः तेषामुद्धामवीर्याणाम् अष्टादश महारथाः आसन्नुदारयशसः तेषां नामानि मे शृणु प्रद्युम्नश्चानिरुद्धश्च दीप्तिमान् भानुरेव च साम्बो मधुबृहद्भानुः चित्रभानुर्वृकोरुणः पुष्करो वेदबाहुश्च श्रुतदेवः सुनन्दनः चित्रबाहुर्विरूपश्च कविर्न्यग्रोद एव च एतेषामपि राजेन्द्र तनुजानां मधुद्विषः प्रद्युम्न आसीत् प्रथमः पितृवद्रुक्मिणी सुतः स रुक्मिणो दुहितरम् उपये मे महारथः तस्मात् सुतो निरुद्धोऽभूत् नागायुधबलान्वितः स चापि रुक्मिणः पौत्रीं दौहित्रो जगृहे ततः वज्रस्तस्याभवद्यस्तु मौसलादवशेषितः प्रतिबाहुरभूत्तस्मात् सुबाहुस्तस्य चात्मजः सुबाहो शान्तसेनोऽभूत् शतसेनस्तु तत्सुतः
नह्येतस्मिन् कुले जाताः अधना अबहु प्रजाः अल्पायुषोऽल्पवीर्याश्च अब्रह्मण्याश्च जज्ञिरे यदुवंशप्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुम् अपि वर्षायुतैर्नृप तिस्रकोट्यसहस्राणाम् अष्टाशीतिशतानि च आसन् यदुकुलाचार्याः कुमाराणामिति श्रुतम् संख्यानं यादवानां कः करिष्यति महात्मनां यत्रायुतानामयुतलक्षेणास्ते स आहुकः देवासुराः वहताः दैतेया ये सुदारुणाः ते चोत्पन्ना मनुष्येषु प्रजा तृप्ता बबाधिरे तन्निग्रहाय हरिणा प्रोक्ता देवा यदो कुले अवतीर्णा कुलशतं तेषामेकाधिकं नृप तेषां प्रमाणं भगवान् प्रभुत्वेनाभवद्धरिः ये चानुवर्तिनस्तस्य ववृधुः सर्वयादवाः शय्यासनाटनालापक्रीडास्नानादिकर्मसु न विदुः सन्तमात्मानं कृष्णय कृष्णचेतसः तीर्थं चक्रे नृपोनं यदजनियदुषु स्वसरित्पादशौचम् विद्विट्स्निग्धास्वरूपं ययुरजितपराश्रीर्यदर्थे न्ययत्नः यन्नामामङ्गलग्नं श्रुतमदगदितं यत्कृतो गोत्रधर्मः कृष्णस्यैतन्न चित्रं क्षितिभरहरणं कालचक्रायुधस्य जयति जननिवासो देवकी जन्मवादो यदुवरपर्षत्स्वैर्दोर्भिरस्यन्न धर्मं स्थिरचरव्रजिनग्नः सुस्मितश्रीमुखेन व्रजपुरवनितानां वर्धयन् कामदेवम् इत्थं परस्य निजवर्त्मरि रक्षयात् लीलातनोस्तदनुरूपविडम्बनानि कर्माणि कर्मकषणानि यदुत्तमस्य श्रूयादमुष्य पदयोरनुवृत्तिमिच्छन् मध्यस्तयानुसवमेधितया मुकुन्द श्रीमत्कथाश्रवणकीर्तनचिन्तयैति तद्धाम दुस्तरकृतान्तजवापवर्गं ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यदर्थाः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां दशमस्कन्दे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम नवतितमोऽध्याय।